इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः झाः। आदौ मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी नीति आयोगस्य उपवेशने प्रत्येकं राज्यम् आग्रहम् अकरोत् यत् वैश्विक मानकानामनुरूपं न्यूनातिन्यूनम् एकं पर्यटनस्थलं विकसिताय सर्वाणि आवश्यकानि सौविध्यानि आधारभूत संरचनाः च प्रदद्यात्। भारतेन संयुक्तराष्ट्रसंघस्य सुरक्षा परिषदि आतंकवादस्य विषये कट्वालोचितं पाकिस्तानम्। विदेशमन्त्री सुब्रह्मण्यम जयशंकरः आतंकवादं विरुध्य भारतं प्रति जर्मनी देशस्य समर्थनमभिलक्ष्य प्रकटितवान् कार्तज्ञभावम्। केरल राज्ये प्रावृट्कालः निर्धारित दिनाङ्कात् 8 दिनानि पूर्वमेव आगतः। अपि च क्रीडावार्तासु भारते क्रिकेट नियन्त्रण मण्डलेन आतिथ्यस्य इंग्लैण्ड विरुद्धस्य आगामि 5 क्रीडा श्रृंखलायाः कृते 16 सदस्यीय भारतीय निकेश क्रिकेट दलस्य घोषणा कृता। भारतीय दलस्य नूतनः नायकः भविष्यति शुभमन गिलः। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी प्रत्येकं राज्यम् आग्रहम् अकरोत् यत् वैश्विक मानकानामनुरूपं न्यूनातिन्यूनम् एकं पर्यटनस्थलं विकसिताय सर्वाणि आवश्यकानि सौविध्यानि आधारभूत संरचनाः च प्रदद्यात्। नवदिल्ल्यां नीति आयोगस्य 10मस्य शासक परिषदः उपवेशनस्य अध्यक्षतां कुर्वन् प्रधानमन्त्री नरेन्द्र मोदी पर्यटनं वर्धयितुं समीपस्थ नगराणां विकासाय च एकं राज्यम् एकं वैश्विकं गन्तव्यम् इति उपक्रमे बलं दत्तवान्। द्रुतगत्या नगरीकरणं प्रकाशयन् सः विकासेन नवाचारेण स्थायित्वेन च प्रेरित भविष्याय सज्जितानां नगराणाम् आह्वानं कृतवान्। प्रधानमन्त्रिणा मोदिना केन्द्र राज्याभ्यां सहयोगेन द्रुततर विकासस्योपरि बलं दत्तं यत् यदा प्रत्येकस्य राज्यस्य विकासः भवति तदैव भारतमपि विकसितं भवति। सः सम्मानपूर्णैः विधीनां नीतीनां च महिलानां कार्यबले अधिकाधिकं समावेशस्यापि आग्रहं कृतवान्। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः, आन्ध्रप्रदेशस्य मुख्यमन्त्री चन्द्रबाबू नायडू, हिमाचलप्रदेशस्य मुख्यमन्त्री सुखविन्दर सिंह सुक्खू, मध्यप्रदेशस्य मुख्यमन्त्री मोहन यादवः, छत्तीसगढ़स्य मुख्यमन्त्री विष्णुदेव साई इत्यादयः सभायां भागं गृह्णन्ति। केन्द्रशासित प्रदेशानाम् उपराज्यपालाः, केन्द्रीयमन्त्रिणः, नीति आयोगस्य उपाध्यक्षः, सदस्याः, मुख्य कार्यकारी चापि अस्मिन् सत्रे उपस्थिताः आसन्। अस्मिन् वर्षे शासक परिषदः उपवेशनस्य विषयः अस्ति 47-2020 विकसित भारताय विकसितं राज्यम्। कार्यसूचनायाः प्रमुखविषयेषु उद्यमशीलतायाः प्रवर्धनं, कौशल संवर्धनं, स्थायि वृत्त्यवसराणां जननं च अन्तर्भवति। एषः उपक्रमः राज्येभ्यः आग्रहं करोति यत् ते राष्ट्रिय लक्ष्यैः, समयबद्ध लक्ष्यैः च सह संगतं, साहसिकं, समावेशी, दीर्घकालिक दृष्ट्या प्रतिवेदनानां रूपरेखायाः निर्माणं कुर्वन्तु। भारतेन संयुक्तराष्ट्रसंघस्य सुरक्षा परिषदि आतंकवादस्य विषये पाकिस्तानं कट्वालोचितं, यतः भारतं बहुभ्यः वर्षेभ्यः पाकिस्तान प्रायोजितातंकवादम् आक्रमणं च सम्मुखीकरोति इति। संयुक्तराष्ट्रे भारतस्य स्थायी प्रतिनिधिः पर्वतमेनी हरीशः सशस्त्र संघर्षेषु नागरिकाणां सुरक्षा विषये एकस्मिन् मुक्तवादविवादे एतत् अवोचत्। सः अवदत् यत् पाकिस्तान देशः भयोत्पादनम्, आतंकवादं मुहुर्मुहुः प्रवर्धयति। श्री हरीशः अवोचत् यत् सद्यः एव सिन्दूराभियाने मृतानां कुख्यातानां भयोत्पादकानां आततायिनां अन्त्येष्टि संस्कारे पाकिस्तानस्य वरिष्ठाः सर्वकारीय कार्यकर्तारः, आरक्षकाः, सैन्यबलस्य अधिकारिणः च भागं गृहीतवन्तः। Pakistan has repeatedly used its civilian cover to advance the cause of terrorism. We just recently saw senior government, police and military officials pay respects at the funeral of noted terrorists targeted by Operation Sindoor. A nation that makes no distinction between terrorists and civilians has no credentials to speak about protecting civilians.
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमन्त्री सुब्रह्मण्यम जयशंकरः आतङ्कवादं विरुध्य भारतं प्रति जर्मनी देशस्य समर्थनमभिलक्ष्य कृतज्ञतां प्रकटितवान्। जर्मनी देशस्य बर्लिन नगरे जर्मन काउंसिल ऑन फॉरेन रिलेशंस इत्यत्र वार्तालापं कुर्वन् डॉक्टर जयशंकरः अवदत् यत् जर्मनी देशस्य भयोत्पादक आक्रमणस्य निन्दया भारतम् उल्लसितम् अस्ति। डॉक्टर जयशंकरः अवदत् यत् पाकिस्तानदेशः आतङ्कवादं शस्त्ररूपेण बहुभ्यः वर्षेभ्यः प्रयुक्तवान्, भयोत्पादकेभ्यः आश्रयं च दत्तवान्। डॉक्टर जयशंकरः पहलगाम भयोत्पादक आक्रमणस्य निन्दाम् अकरोत् यत् न केवलं जम्मू कश्मीर प्रदेशयोः अपितु भारतस्य अन्येषु भागेषु अपि लक्ष्यम् अकरोत्। विदेशमन्त्रिणा भारत जर्मनी सम्बन्धस्य विषये उक्तं यत् उभय देशयोः मध्ये रक्षा सुरक्षा क्षेत्रयोः परस्पर सम्बन्धाः अतीव सुदृढौ भविष्यतः इति। There's virtually no country which would say, I approve of what is done, or no country which would say, I don't condemn what was done. And I have the right to defend myself, my people. I have the right to secure my country. Much of the world would agree with. And I'm happy to say that Germany does. We are very encouraged both by the very early condemnation of the terrorist attack, as well as the very clear message which we got on the 7th of May and again today from Minister Wadeful, that Germany recognizes India's right to defend itself against it. दक्षिण पश्चिम वृष्टिकालः अद्य केरल राज्ये 16 वर्षेषु प्रथमवारं निर्धारित दिनाङ्कात् 8 दिनानि पूर्वमेव आगतः। केरल राज्ये सामान्यतः जून मासस्य 1 दिनाङ्के प्रावृट्कालः आयाति। भारतीय ऋतुविज्ञान विभागेन संसूचितं यत् इतः पूर्वं केरल राज्ये 9,200 वर्षे प्राग् प्रावृट्कालः आगतः। एतदतिरिच्य ऋतुविभागः सूचयति यत् कर्णाटकस्य कारवार, शिवमोग्गा, हसन, मैसूरु क्षेत्रेषु प्रावृट्टम् आयाति। सममेव महाराष्ट्रस्य च कतिपय जनपदेषु वृष्टिः दृश्यते। भारतीय ऋतुविज्ञान विभागेन 7 जनपदेषु नारङ्गवर्णीया सञ्चेतना अपि च 2 राज्ययोः कृते रक्तवर्णीया सञ्चेतना प्रकटिता। बैडमिण्टन क्रीडायां शीर्ष भारतीय क्रीडकः किदम्बी श्रीकान्तः अद्य जापानस्य यूशी तनाका इत्यस्मै पराजित्य मलेशिया मास्टर्स क्रीडायाः पुरुष एकल अन्तिम क्रीडायां प्रविष्टवान्। 21,200 वर्षे वैश्विक चैम्पियनशिप्स क्रीडायां रजत पदक विजेता 32 वयोवर्षीयः क्रीडकः उपान्त्यचक्रीय क्रीडायां 21-18, 24-22 इत्यङ्कान्तरालेन विजयं प्राप्तवान्। भारते क्रिकेट नियन्त्रण मण्डलेन आतिथ्यस्य इंग्लैंड विरुद्धस्य आगामी 5 क्रीडा श्रृंखलायाः कृते 16 सदस्यीय भारतीय निकष क्रिकेट दलस्य घोषणा कृता, यत् जून मासस्य 20 दिनाङ्कात् आरभ्यते। भारतीय दलस्य नूतनः निकष दल नायकत्वेन शुभमन गिलः, दलस्य उपनायकत्वेन ऋषभ पन्तः चयनितौ। भारतस्य कृते नवयुगस्य आरम्भः भविष्यति, यत्र विराट कोहली रोहित शर्मयोः निकष निवृत्तिः अभवत्। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्नैः क्रियाकलापैः संवलितस्य संस्कृत साप्ताहिकीति विशिष्ट कार्यक्रमस्य प्रसारणम् आकाशवाण्याः MF गोल्ड प्रवाहिकातः श्वः रविवासरे मध्याह्ने 1:30 भविष्यति। कृपया शृण्वन्तु इति वार्ताः।